ओम श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दा शक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदस्वरूपं। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। अदध्यानम्। ओम खड्गं चक्रगदेषु चापपरिघां शूलं भुशुण्डीं शिरः, शङ्खं सन्ददधीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां, नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां, यामस्तौ स्वपि देहरौ कमलजो हन्तुं मधुङ्कैढवम्। ओम नमः चण्डिकायै। ओम ऐं मार्कण्डेय उवाच। सावर्णिसूर्यतनयो यो मनोक्लभ्यतेष्टमः, निशामय तदुत्पत्तिं विस्तराद्गदतो मम। महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः। स्वारोजिषेन्द्रे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले। तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान्, बभूव शत्रवो भूपाः कोला विध्वंसिनस्तदा। तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः, न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः। तदस्वपुरमायातो निजदेशाधिपो भवत, आक्रान्तः महाभागः तैस्तदा प्रबलारिभिः। अमात्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः, कोशो बलं चापहृतं तत्रापि स्वपुरे ततः। ततो मृगयाव्याजेन हृदस्वाम्यस्य भूपतिः, एकाकी हयमारुह्य जगामगहनं वनं। स तत्राश्रममुद्राक्षीत् द्विजवर्यस्य मेधसः, प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम्। तस्थो कञ्चित् सकालं च मुनिना तेन सत्कृतः, इदश्चेदश्च विचरन् तस्मिन् मुनिवराश्रमे। सोचिन्तयत् तदा तत्र मम त्वाकृष्टचेतनः, मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत्। मद्भृत्यैस्तेरसद्वृत्तैः धर्मदः पाल्यते न वा, न जाने स प्रधानो मे शूरहस्ती सदा मदः। मम वैरिवशं यातः कान् भोगानुपलप्स्यते, ये ममानुगता नित्यं प्रसादधनभोजनैः। अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम्, असम्यग् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम्। सञ्जितस्वोदिदुःखेन क्षयं कोशो गमिष्यति, एतच्चान्यच्च सततं चिन्तयामास पार्थिवः। तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शतः, सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः। सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे, इत्याकर्ण्यवजस्तस्य भूपते प्रणयोदितम्। प्रत्युवाच सतं वैश्यः प्रश्रया वनतो नृपं। वैश्य उवाच समाधिर्नाम वैश्योऽहम्, उत्पन्नो धनिनां कुले, पुत्रदारेर्निरस्तश्च धनलोभादसाधुभिः। विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं, वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां, प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः। किन्नु तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतं, कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः। राजोवाच यैर्निरस्तो बलान् लुब्धैः पुत्रधारादिभिर्धनैः
तेषु किं भवदस्नेहम् अनुबध्नादिमानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवान् अस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः। यै सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पदि स्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु। तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते करोमि किं यन्न मनः तेष्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्थौ सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः। कृत्वा तुतो यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कदाः काश्चित् चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवं स्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वच्चित्ताय तदामिना। मम त्वं गतराज्यस्य राज्याङ्गेषु अखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम। अयं च निगृतपुत्रैः धारेर्भृत्यैस्ततोज्झितः स्वजनेन च सन्त्यक्तः तेषु हार्दी तथाप्यति। एवमेष यत्तदाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वागृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममासि च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग यादि चैवं पृथक् पृथक्। दिवान्ता प्राणिनः केचित् रात्रावन्धास्तदा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजा सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्य तथोभयोः। ज्ञानेऽपि सति पश्येतान् पतङ्गान् छावचञ्चुषु कणमोक्षाधृतान् मोहात् पीड्यमानान् अभिक्षुधा। मानुषामनुजव्याघ्र साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्मेतान् किन्न पश्यति। तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा। तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पदेः महामाया हरेश्चेषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये। सा विद्या परमा मुक्तेः हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मा स्याच्च किन्विज। यत्प्रभावाच्च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिः तया सर्वमिदं तदं तदापि तत्समुत्पत्तिः बहुधा श्रूयता मम। देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुः जगत्येकार्णवीकृते आस्तीर्ये शेषमभजत् कल्पान्ते भगवान् प्रभुः। तदादौ
असुरौ घोरौ विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तौ असुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरेः हरिनेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धारिते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं श्रीः त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिः त्वं शान्तिः क्षान्तिरेव च अग्निनी शूलिनी घोरा गतिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यत्यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणम् अहमीशान एव च कारिदासे यदोत्स्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः उदारैर्देवि संस्तुता मोहयैतो दुरादर्शौ असुरो मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतो महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथः तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः स ददृशे जतौ मधुकैटभौ दुरात्मानौ अतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्वं ब्रह्माणं जनितोद्यमौ समुत्थाय तदस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यधि बलोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरोस्मत्तो म्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्याहुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां च हिनयत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूय शृणु वदामि ते ऐं ॐ
इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवतो नाम प्रथमोऽध्यायः। ओम अथ द्वितीयोऽध्यायः। ओम मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं महालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। अदध्यानम्। ओम अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिपमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषे सुराणाम् अधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैः देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भून्महिषासुराः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन् महिषासुरज्येष्ठितं त्रिदशा कथयामासुः देवाभिभवस्तरम् सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वकथितं सर्वम् अमरारिविज्येष्ठितं शरणं व प्रपन्ना स्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वजांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽधिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतं सुमहत्तेजः तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्त दिगन्धरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा यदभूच्चां भवं तेजः तेना जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मद्यं च इन्द्रेण चाभवत् वारुणेर्जजङ्घोरु निदम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूना चकराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ता सम्भूताः प्राजापत्येन तेजसा नयनत्रिदयं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशि समुद्भवां तामिलोक्यमुदं प्रापुः अमरा महिषार्दिताः शूलं शूलाग्निष्कृष्य ददौ तस्यैपि नागधृग चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणशक्तिं ददौ तस्यै उदाशनः मारुतो दत्तवांश्चापं बाणपूर्णे तदेषुति वज्रमिन्द्रसमुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताजगजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां
ददौ ब्रह्माकमण्डलम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरो विमलो तद्वत् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंशनम् अम्लानपङ्कजामालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चादिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै दत्तेय पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तदा सम्मानिदाननादोच्चैः साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापूरितं नभः अमायतादिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला देवा लोकाः समुद्राश्च जगम्बिरे चचारवसुधा चेरुः सकलाश्च महीधराः जयेति देवाश्च मुदा कामोजुसिंहवाहिनी तुष्टुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्तुरुदायुधाः आह किमेतत् इति क्रोधात् आभाष्य महिषासुरः अभ्यदावदतं शब्दम् अशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयान् त्रिषाम् पादाक्रान्त्यानदभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपादालां धनुर्यानि स्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां तदप्रभवृते युद्धं तया देव्या सुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैः आदिपिरदिगन्धरं महिषासुरसेनाहि चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैः चतुरङ्गबलान्वितः रथनाम युधे षड्भिः उदग्राख्यो महासुरः अयुध्यतायुधानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैः असिलो महासुरः आयुधानां शदेषड्भिः बाष्कलो युयुधेरणे गजवाजिसहस्रौघैः अनेकैः परिवारितः वृदोरदानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्यो युधानां च पञ्चाशद्भिरथायुधैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनागहैर्वृताः युयुधसंयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृदो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तदा युयुधसंयुगे देव्यां खड्गैः परशुपट्टिशैः केचिच्च जिक्षुभुशक्तिः केचित् पाशां तथा परे देवीं खड्गप्रहारैस्तु एतां हन्तुं प्रजक्रमुः सापि देवी तदस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रजिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि जेश्वरी सोऽपि क्रुद्धो दुदसडो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेषु विबहुदाशनः
निःश्वासान् मुमुजेयांश्च युध्यमानारणेऽम्बिका त एव सद्य सम्भूता गणाः शतसहस्रजः युयुधुस्ते परशुभिः बिन्दिपालासिवट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्खां तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पादयामास जैवान्यान् घण्टास्वननि विमोहितान् असुरान् भुविपाशेन भद्वा चान्यान् अकर्षयत् केचिद्विधाकृतास्तीक्ष्णैः खड्गपातैस्तथा परे विबोधितानिपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षति निरन्तरा शरौघेन कृता केचित्प्रणाजिरे शेनानुकारिण प्राणान् मुमुजुस्त्रीदशार्दनाः केषाञ्चिद्बाहवश्चिन्नाः छिन्नग्रीवा तथा परे शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्या महासुराः एकबाह्वक्षिचरणाः केचिद्देव्याद्विधाकृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः न नृदुश्चाप्सरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्दृष्टिपाणयः तिष्ठतिष्ठे विभाषन्तो देवी मन्ये महासुराः पादिदैरतनागाश्वैः असुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत् स महारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिना क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्ये क्षयं यथावह्निः तृणदारुमहाजयम् स च सिंहो महानाद मुत्सृजन् धुतकेसरः शरीरेभ्योमरारीणाम् असूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथेषां तुदुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः।